इदानीं विषयः वेदाङ्गत्वेन व्याकरणं प्रस्तोत महामहोपाध्यायः श्री वि श्रीवत्साङ्काचार्यः चेन्नै अत्र प्रतिपाद्य विषयाः एवं भवन्ति अथ शब्दानुशासनम् इत्यस्य प्रथमसूत्रत्वम् अनन्तरं सस्वर व्यवहारः संस्कृतभाषया लोकवेद उभयसाधारणः इति अनन्तरं पूर्वं संस्कृतं व्यावहारिकम् आसीत् इति प्रतिपादनं प्रातिशाख्यादि विषयकम् अनन्तरं व्युत्पत्तिपक्षविषयकञ्च विवरणं व्याकरणस्य वेदाङ्गत्वे हेतवः प्रयोजनानि च वार्तिकोक्तानि पञ्च रक्षा ऊहः आगमः लघु असन्देहः इति अनन्तरं चत्वारि शृङ्गा इति मन्त्रस्य विशेषार्थप्रतिपादनं कर्णाटके मुळबागिलु इति स्थाने नृसिंहदेवस्य रूपं प्रति एतदनन्तरं वर्णानां विषये विवरणं व्याकरणशास्त्रं नित्यनैमित्तिककाम्यस्तरेषु पठनीयम् इति प्रतिपादनम् अनन्तरं व्याकरणशास्त्रे स्त्रीणामधिकारः आसीत् अन्यतरस्याम् इति सूत्रगतविकल्पद्योतकपदस्य